पुष्पावती फलनीर्यवती योपां पुष्पं वेद पुष्पवान् प्रजवान् वसुमान् भवति। अस्मिन् कलशे अकरादिब्रह्मणमावाह्य स्थापयामि पूजयामि। अस्मिन् कलशे दुर्गामावाहयामि स्थापयामि पूजयामि। क्षेत्रपालकमावाहयामि स्थापयामि पूजयामि। अभयङ्करमावाहयामि स्थापयामि पूजयामि। सप्तास्य संप्रदायः त्रिसप्तसम्पत्कृताः देवाय तेजमतं पुरुषदेवस्य देवाय तेजमतं तदवसं दस्यधिराज्यं ग्रीष्मग्रस्रद्भिः वस्त्रमात्रं पुष्पं स्वप्यमज्ञं वेदं परमं पवित्रं प्रजापतिं साधु आयुष्यमग्रं प्रथमं च रुद्रं यज्ञोपवेतं यज्ञोपवेतमनस्ते यज्ञपदार्थं पुष्पं समर्पयामि। तस्मात् यज्ञसर्वतः सम्भृतमृतराज्यं वसूस्तवश्चक्रे वायव्यानो आरण्यान् रामयास्य दुर्गादेवतामः गन्धान्धारयामि। श्रीर्मे भजता लक्ष्मीर्मे नस्य समरसक्कामावति वाच सच्चिमश्रीमहे वशुरागमनस्मै श्रीश्रेतां यशः दुर्गादेवतान् अलङ्करणार्थम् अक्षतां समर्पयामि। कर्तमेन प्रजाभूता मयि शम्भव कर्तमा श्रियं वासमे मातृपद्मानं पुष्पाणि पूजयामि। सायंत्രം ओम शंकराय नमः पादौ पूजयामि। चपलाय नमः गुरुभौ पूजयामि। कान्त्यै नमः लिङ्गे पूजयामि। सर्वमङ्गलाय नमः जानवे पूजयामि। विष्णुसहस्राय नमः कटिं पूजयामि। अर्णवोदराय नमः उदरं पूजयामि। कमुकण्ठाय नमः कण्ठं पूजयामि। पूर्णेन्द्रभक्त्राय नमः वक्त्रं पूजयामि। कुन्दपुष्पदन्ताय नमः दन्तान् पूजयामि। नासाग्रमोद्याय नमः नासिकां पूजयामि। सूर्येन्द्राग्निधारिणे नमः नेत्रे पूजयामि। सहस्रशिरसे नमः शिरः पूजयामि। श्रीदुर्गादेवतायै नमः सर्वाण्यङ्गानि पूजयामि।